व्याख्यदायते पुरुत्रा देव्या अक्षभिः विश्वाधिसृजोधिता ओर्वप्रा अमर्त्या निवतो देव्यो उद्वदाः ज्योतिषा बाधते तमाः निरुस्वसारमस्कृतोषसं देव्यायति अपेदोहासते तमाः सा नो अद्य यस्या वयं यावन्न विक्ष्महि वृक्षेण वा सतिं वयः निग्रामास अवीक्षत निपद्वन्तो निपक्षिणः
निश्चेनासश्चिदर्थिनः यावया वृक्या अमृकं यवयस्ते नमोर्म्ये अथानः सुतरा भव उपमापेऽपि सत्तमः कृष्णं व्यक्तमस्थित उषारिणे वा यातय उपाते गाजिवाकारं वृणीष्वदोजितदिवः रात्रिस्तमन्न जिज्ञुषे अरायिकाने विकाटे गिरिगच्छ सजान्वे शरम्बेढस्य सत्त्वाभिस्तेभिष्ट्वा चातयामसि चत्तो इतश्चत्तामुतः सर्वा भ्रूणान्यारुषि अराय्यम् ब्रह्मणस्पते तीक्ष्णा गोदृशन्नीः अदो यद्दारुप्लवते सिन्धो पारे अपौरुषम् तदारभस्व दुर्हणो तेन गच्छ परस्तरम् यद्ध प्राचीरजगन्तोरो मण्डूरधानिकीः हता इन्द्रत्यजत्रवः सर्वे बुद्बुदयाशवः परिमे कामानेषत पर्यग्निमाहृषत देवेष्वक्रतश्रवः कजिमा आदाधर्षति शतमानम् भवति शतायुः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति हरिः ओम्।